ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु प्राग्दीव्यतीयप्रकरणे भवामः। प्रकरणस्यास्य तृतीयः पाठः गतपाठः अस्माकं क्रमे सम्पन्नः। तस्मिन् तृतीये पाठे वयं सर्वादौ तावत् तत्र सूत्रं पठितवन्तः पिष्टाच्च इति। तत्र तस्य विकारः इति अर्थः प्रवर्तमानः अस्ति, तस्य अवयवः इति च। तत्र तस्य विकारः इत्यस्मिन् अर्थे पिष्ट इति शब्दात् मयट् इति प्रत्ययः भवति इति तस्य अर्थः दृष्टः। पिष्टमयम् इति रूपं तत्र साधितं। तर्हि तत्र कश्चन कविप्रयोगः अथवा शिष्टप्रयोगः कथं पैष्टीसुरा इति चेत् तत्र सामान्यविवक्षया तस्येदम् इत्यनेन अण क्रियते चेत् अण्णन्तत्वात् ङीपि सति पैष्टी इत्यपि रूपं सिद्धं भवति इति पठितं। तदनन्तरं सूत्रम् अस्माभिः पठितं संज्ञायां कन् इति। तत्र पिष्ट इति शब्दात् संज्ञायां गम्यमानायां कन् प्रत्ययः भवति षष्ठ्यन्तादेव इति तस्य अर्थः दृष्टः। पिष्टस्य विकारः पिष्टकः इति रूपं भवति। तत्र पूपः अपूपः पिष्टकः स्यात् इति कोशस्य उदाहरणमपि अस्माभिः दृष्टम्। तदनन्तरं सूत्रम् अस्माभिः पठितं व्रीहेः पुरोडाशे इति। तत्र व्रीहि इति शब्दात् षष्ठ्यन्तात् मयट् इति प्रत्ययः भवति पुरोडाशार्थे गम्यमाने। पुरोडाशरूपः विकारः तत्र यदि विवक्षितः भवति तर्हि तत्र व्रीहिमयः पुरोडाशः इति उदाहरणं साधितं। तत्र व्रीहि इत्यस्मात् तत्र बैल्वादिभ्यश्च इत्यनेन बिल्वादिभ्यो इत्यनेन अणप्राप्यमाणः आसीत्, परन्तु तमणं प्रबाध्य प्रकृते मयट् प्रत्ययः एतेन सूत्रेण विधीयते। अतः व्रीहिमयः इति उदाहरणं साध्यते। व्रैहं तु अन्यद् भवति, नाम पुरोडाशभिन्नः यः विकारः व्रीहेः सः व्रैहः अथवा तद् व्रैहम् इति वक्तुं शक्यते। पुरोडाशः यदि विवक्षितः तर्हि तु व्रीहिमयः इत्येव तत्र उच्यते। तदनन्तरम् असंज्ञायां तिलयवाभ्याम् इति सूत्रम् अस्माभिः पठितं। तेन सूत्रेण क्षन्तव्यः तेन सूत्रेण उच्यते यत् संज्ञाविषयः यत्र गम्यमानः न भवति तत्र तिलशब्दात् यवशब्दादपि मयट् इति प्रत्ययः भवति। तिलमयं यवमयम् अयञ्च प्रत्ययः तदेव तस्य विकारः इत्यस्मिन् अर्थे। संज्ञायां तु तैलं यावकः इति एव रूपं भवति। असंज्ञायां तिलमयं यवमयम् इत्येवं रूपं भवति इति तत्र अस्माभिः दृष्टम्। ततश्च तालादिभ्योऽण् इति सूत्रम् अस्माभिः पठितं। तालादिगणपठितेभ्यः शब्देभ्यः तत्र अवयवार्थे तस्य अवयवः तस्य विकारः इत्यस्मिन् अर्थे अणप्रत्ययः भवति इति अर्थः अस्माभिः दृष्टः। तत्र तालादपि धनुषि वाच्य नाम धनुरर्थे गम्यमाने एव अयम् अणप्रत्ययः भवति। अङ्मयटोः अयम् अपवादः भवति इत्यपि तत्रैव दृष्टं। तालं धनुः इति उदाहरणं साधितं। धनुरतिरिक्तः यः विकारः सः तु तत्तु अन्यत् तालमयम् तत्र अन्यत् भिन्नं रूपं यद् भवति तत्तु तालमयं तत्र मयडेव भवति इति। ऐन्द्रायुधम् इति इन्द्रायुधशब्दः तालादिगणे पठितः इति कृत्वा तदपि अन्यद् रूपम् अस्य अन्यदुदाहरणम् अस्य सूत्रत्वेन अस्माभिः पठितं।
तदनन्तरं सूत्रं पठितं जातरूपेभ्यः परिमाणे इति। तत्र जातरूप इति शब्दस्य अर्थः स्फुटीकृतः, सुवर्ण इति अर्थः भवति। अतः तद्वाचकात् शब्देभ्यः तद्वाचकेभ्यः शब्देभ्यः अथवा तत्पर्यायवाचिभ्यः च शब्देभ्यः परिमाणे गम्यमाने तत्र मयिट् इति नैव अण इति प्रत्ययः भवति। हाटकः, सौवर्णः, हाटकः निष्कः, तापनीयः निष्कः, सौवर्णः निष्कः इत्यादीनि रूपाणि अस्माभिः साधितानि। तत्र परिमाणार्थः यदि न भवति तर्हि तु अयम् अण न भवति, तद् मयडेव भवति। अतः हाटकमयी यष्टिः इति प्रत्युदाहरणमपि तत्र दृष्टम्। तदनन्तरं प्राणिरजतादिभ्यो इति सूत्रम् अस्माभिः पठितम्। तस्य अर्थः च नाम प्राणिवाचकाः ये शब्दाः अपि च रजतादिगणे पठिताः ये शब्दाः तेभ्यः शब्देभ्यः तस्य अवयवः इत्यस्मिन् अर्थे, तस्य विकारः इत्यस्मिन्श्च अर्थे ऐ इति प्रत्ययो भवति। बाकं, राजतम् इति उदाहरणद्वयं तत्र अस्माभिः साधितमपि। ततः परम् अस्माभिः सूत्रं पठितं यतश्च तत्प्रत्ययात् इति। तत्र नाम विकारार्थे अवयवार्थे च नाम तस्य विकारः तस्य अवयवः इत्यस्मिन् अर्थे च तत्र ङित् प्रत्ययाः ये विहिताः वर्तन्ते येभ्यः शब्देभ्यः तदन्तेभ्यः नाम इदन्तेभ्यः तत्र अवयवार्थे विकारार्थे च ऐ इत्येव प्रत्ययः भवति इति दृष्टम्। व्याख्यायाम् अपि तत्र विचाराः दृष्टाः, प्रत्याख्यानपक्षाः अपि तत्र चिन्तितः। तदनन्तरं सूत्रम् अस्माभिः आरब्धं क्रीतवत् परिमाणात् इति। तत्र क्रीतवत् परिमाणात् इत्यत्र तस्य सूत्रस्य अस्माभिः पदच्छेदः, तस्य अर्थः च अस्माभिः दृष्टः। सामान्यः अर्थः दृष्टः वर्तते, विशिष्टः तु अर्थः तत्र व्याख्यानुसारं द्रष्टव्यः वर्तते इति। तर्हि तदेव सूत्रं च वयम् अधुना पठन्तः स्मः। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तिः इत्थमासीत्। भाष्ये तु विकारावयवप्रत्ययान्तात् पुनस्तत्प्रत्ययाः अनभिधानात् न इत्याश्रित्य सूत्रमिदं प्रत्याख्यातम् इति यथा तत्र उक्तं वर्तते तद्वद् इदं सूत्रं प्रत्याख्यातं यथा भाष्ये तथा तत्रत्यं सिद्धान्तं किञ्चित् अत्र व्याख्याता उक्तवान् अस्ति। इतः अग्रे क्रीतवत् परिमाणादिसूत्रं पठितम् अस्ति, तस्य अर्थे अस्माभिः इदानीं चिन्तनं वर्तते, कर्तव्यं। समीचीनम्। अस्तु, तर्हि किं कथयति व्याख्याताः अग्रे इति चेत् उपाधिनेति मूले द्रष्टव्यम्। कथयति प्राग्वहते ष्ठक् इत्यारभ्य क्रीतार्थे ये प्रत्ययाः येनोपाधिना परिमाणाद्विहिताः ते तथैव विकारे अतिदिश्यन्ते इति क्रीतवत् परिमाणात् इत्यस्य अर्थः वर्तते। सम्यक् अस्य सरलतया अर्थः कथम् अवगन्तव्यः इति चेत् व्याख्यातारं पश्यन्तु। सः उपाधिना इत्यस्य आदौ अर्थं वदन् अस्ति। कथयति प्रकृत्यादिविशेषेण इति। अर्थात् पश्यन्तु, सरलतया आदौ विषयं शृण्वन्तु। अग्रे प्राग् वहते ष्ठक् इत्यस्मिन् अधिकारे तेन क्रीतम् इत्यस्मिन् अर्थे केचन प्रत्ययाः उक्ताः वर्तन्ते विविधाभ्यः प्रकृतिभ्यः। तर्हि यथा तत्र
तेन क्रीतम् इत्यस्मिन् नाम प्राग्वते ठक् तत्र ठक् ठगधिकारे एतावता वयम् अणधिकारे स्मः, प्रथमे महोत्सर्गे स्मः। ठगाख्यः महोत्सर्गः यदा पठिष्यते तस्मिन् तेन क्रीतम् इत्यस्मिन् अर्थे याभ्यः प्रकृतिभ्यः ये प्रत्ययाः विहिताः वर्तन्ते ताभ्यः प्रकृतिभ्यः ते एव प्रत्ययाः प्रकृते तस्य विकारः इत्यस्मिन् अर्थे अपि नैव परिमाणात् परिमाणवाचकेभ्यः तत्र परिमाणार्थे अपि अथवा परिमाणवाचकेभ्यः प्रातिपदिकेभ्यः अपि भवन्ति इति। पुनः मूलपङ्क्तिं पश्यामः। प्रागुतिष्ठति इत्यारभ्य क्रीतार्थे ये प्रत्ययाः येनोपाधिना परिमाणाद् विहिताः इति। नैव नाम तत्र क्रीतवत् अर्थात् तेन क्रीतम् इत्यस्मिन् अर्थे तत्र येनोपाधिना परिमाणात् नाम उपाधिना अर्थात् प्रकृतिविशेषेण इति खलु। अपि च तत्र परिमाणमपि भवति। अश्वेन क्रीता अश्वक्रीति अथवा शतेन क्रीतं शत्यं नाम कियता क्रीतं तत्र परिमाणम् अस्ति तस्याम् एतावद्भिः रूप्यकैः अथवा एतावता धनेन एतत् क्रीतम् अथवा अमुकं वस्तु क्रीतं तादृशपरिमाणमपि तत्र विहितं वर्तते। अतः तत्र उच्यते परिमाणाद् विहिताः ते तथैव विकारे अतिदिश्यन्ते। सत्यं सत्यम्। अतिदेशः विकारार्थे एव, विकारार्थे अवयवार्थे च। अवयवार्थे मूले तु नोक्तं, विकारार्थे इत्येव उक्तं, विकारे अतिदिश्यन्ते इति। एवं खलु। तर्हि षष्ठ्यन्त नाम तदेव तस्य इति अनुवर्तते एव खलु अत्रापि तस्य विकारः तस्य इति षष्ठ्यन्तं प्रातिपदिकमत्र गृहीष्यते। षष्ठ्यन्तात् प्रातिपदिकात् कीदृशात् प्रातिपदिकात् ते परिमाणवाचकं प्रातिपदिकं स्यात्। अपि च तदेव प्राग्वहते ठक् इति सूत्रात् पूर्वं नैव इति सूत्रे तेन क्रीतम् इति यः अर्थः उक्तः अस्ति तस्मिन् अर्थे याभ्यः प्रकृतिभ्यः ये अर्थाः यस्मिन् परिमाणे उक्ताः वर्तन्ते ताभ्यः प्रकृतिभ्यः ते एव प्रत्ययाः प्रकृते विकारार्थे अवयवार्थे चापि भविष्यन्ति इति तत्र कश्चन विशेषः अस्ति। अत्र एतादृशी व्यवस्था अस्माभिः इदं प्रथमतया एव पठ्यमाना वर्तते इति नास्ति। अस्माभिः गतेषु अपि बहुषु प्रकरणेषु तत्र इदं पठितं वर्तते यत् प्रकरणान्तरे विद्यमानाः प्रकृतयः ताभ्यः च विहिताः प्रत्ययाः अस्माभिः पठ्यमाने प्रकरणे पठ्यमाने च अर्थे यथावत् स्वीक्रियन्ते। अन्यस्मिन् प्रकरणे अन्यस्मिन् अर्थे याः प्रकृतयः ये च प्रत्ययाः ते एव पठ्यमाने प्रकरणे ते प्रत्ययाः ताः प्रकृतयः तस्य प्रकरणस्य ताः प्रकृतयः ते प्रत्ययाः अस्मिन् अर्थे स्वीक्रियन्ते। अर्थभेदः भवति प्रकृतिः प्रत्ययः च प्रकरणान्तरात् स्वीक्रियते। तर्हि एतादृशी या व्यवस्था वर्तते सा व्यवस्था अपि विलक्षणा एव अस्ति। पाणिनेः लाघवेन वक्तुं तत्र किञ्चन वैशिष्ट्यम् अथवा तस्य अत्र महत्त्वं वर्तते। सः परिमितैः शब्दैः बहु किमपि वदति बहु किमपि च साधयति। तर्हि अयं सूत्रार्थो वर्तते। अग्रे किं कथितत् पश्यन्तु। अणादीनाम् अपवादः इति। अणादयः ये प्रत्ययाः प्राप्ताः भवन्ति तेषाम् अयम् अपवादो वर्तते। नाम इदं सूत्रं तेषाम् अपवादसूत्रं भवति इति।
तत्र मूले उदाहरणं प्रस्तूयते किं निष्केण क्रीतं नैष्किकम् इति। तर्हि तत्र तेन क्रीतमित्यस्मिन् तदेव अर्थाधिकारे तत्र सूत्रमेकं पठ्यते किम् असमासे निष्कादिभ्यः एवं खलु। तत्र व्याख्याता कथयति इति क्रीते ठकि नाम असमासे निष्कादिभ्यः इत्यनेन सूत्रेण यच्च सूत्रम् अस्माभिः अग्रे पठिष्यते। क्रीते नाम क्रीतार्थे ठक् प्रत्ययः क्रियते नाम प्रकृते अपि तत्र तु क्रीतार्थः अस्ति एवं खलु। निष्केण क्रीतं नैष्किकम् अग्रे उच्यते, पश्यन्तु मूले पश्यन्तु, एवं निष्कस्य विकारोऽपि नैष्किकः इति। नाम असमासे निष्कादिभ्यः इत्यत्र तु क्रीतार्थे ठक् प्रत्ययः विहितः वर्तते, परन्तु प्रकृते क्रीतवत्परिमाणात् इत्यस्मिन् सन्दर्भे तत्र निष्कस्य विकारः इति अर्थः गृहीतः भविष्यति। पश्यन्तु तर्हि प्रकृतिः तत्रत्या एव का निष्क, प्रत्ययोऽपि तत्रत्य एव कः ठक्, एवं किल। प्रत्ययोऽपि तत्रत्यः एव प्राग्वहते ठक् इत्यस्मिन् अधिकारे तेन कृतम् इत्यत्र पठितः ठक्। अतः प्रकृते तद्वद् अयं ठक् भवति, अर्थभेदः अस्ति। प्रकृते निष्कस्य विकारः नैष्किकः, वयं जानीमः अग्रिमां प्रक्रियां निष्क तदनन्तरं तत्र ठक् प्रत्ययः इकादेशः आदिवृद्धिः अलोपः नैष्क इक नैष्किक सुप्रत्ययः सस्य ऋत्वविसर्गे सति नैष्किकः इति रूपं तत्र भवति सिद्धम्। समीचीनं। ततः व्याख्याता किं कथयति तत् पश्यामः। असमासे निष्कादिभ्यति क्रीते ठञ् सम्पन्नम्। अस्य उदाहरणस्य विचारः सम्पन्नः। अग्रे उच्यते शत्यः शतिक इति। मूले पश्यन्तु, शतस्य विकारः शत्यः शतिकः तत्र कथयति, नाम तत्र तेन क्रीतम् इत्यस्मिन् अर्थे तत्र केन सूत्रेण तत्र कः प्रत्ययः भवति चेत् तदुच्यते शताच्चठन्यतावशते शताच्चठन्यतावशतौ। तत्र तेन सूत्रेण ठन् अपि च यत् इति प्रत्ययः भवति खलु। तर्हि पश्यन्तु, ठनः पक्षे शताच्चठन्यता वशते इति सूत्रमस्ति, न तु वशतौ इति। शतात् च ठन्यतौ ठन्यता वशते इति भवति। तर्हि पश्यन्तु, तत्र ठनः पक्षे रूपं किं, शतशब्दात् ठन् यदि विधीयेत शतिकः, यतः पक्षे किं रूपं शत्यः, एवं खलु। अतः शत्यः इत्यपि रूपं भवति, शतिकः इत्यपि रूपं तत्र भवति। सम्यक्। तर्हि ते एव रूपे अत्रापि भवति। तत्र प्रयुज्यमानेन एव सूत्रेण च प्रकृते अपि ठन् अपि च यत् प्रत्ययः भविष्यति, संशयो नास्ति। परन्तु अर्थभेदः अस्ति। अर्थभेदः केन तत्र प्राप्तः भवति चेत् क्रीतवत् परिमाणात् इत्यनेन प्राप्तः भवति। अतः प्रकृते तदेव शतस्य विकारः शत्यः अथवा शतिकः इति रूपद्वयमपि भवितुम् अर्हति। तत्र कः अर्थः, तेन क्रीतम् इत्यस्मिन् अधिकारे शतेन क्रीतं शत्यं, शतेन क्रीतं शतिकं वा इति वा रूपद्वयं तत्र भवति। सम्यक्। अतः अयं कश्चन विशेषः क्रीतवत् परिमाणात् इति सूत्रगतः वर्तते। अधुना वयम् अग्रिमं सूत्रं पश्यामः। अग्रिमं सूत्रं वर्तते एवम्। उष्ट्राद्विङ् इति
सूत्रे प्रथमं पदं वर्तते उष्ट्रात्, पञ्चमी विभक्तेः एकवचनान्तं वर्तते। ततः हुञ् इति द्वितीयं पदं वर्तते, प्रथमाविभक्तेः एकवचनान्तं वर्तते। ततः प्रकृतसूत्रं प्रति अवयवे च प्राण्यौषधिवृक्षेभ्यः इत्यस्मात् अवयवे इत्यनुवर्तते, तस्य विकारः इति सूत्रम् अनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समार्थानां प्रथमाद्वा इति सर्वमपि अनुवर्तते। तत्र सूत्रार्थः कः इति चेत् मूले तत्र सूत्रार्थः न उक्तः, मुख्यः विषयः उक्तः। सूत्रार्थः यद्यपि स्पष्टः एव अस्ति, तत्र षष्ठ्यन्तात् उष्ट्र इति शब्दात् तस्य विकारः अथवा तस्य अवयवः इत्यस्मिन् अर्थे उञ् इति प्रत्ययो भवति इति तस्य अर्थः। एवं खलु? तर्हि तत्र मूले कथयति, ग्रन्थकारः कथयति, किं पश्यन्तु, प्राण्ययोपवादः इति। तदेव व्याख्याता कथयति प्राण्यय इति, तदनन्तरं स्पष्टं करोति प्राणिरजतादिभ्यो इत्यस्यापवादित्यर्थः। नाम तस्य सूत्रस्य इदं सूत्रम् अपवादसूत्रं भवति इति। एवं खलु? ततः आम्, रूपं साध्यते किम्? औष्ट्रकः। सम्यक्। कथम् अस्य विग्रहः कथं कर्तव्यः इति चेत्, उष्ट्रस्य अवयवः उष्ट्रस्य विकारो वा इत्यस्मिन् अर्थे उष्ट्र इति षष्ठ्यन्तात् उष्ट्राद् उञ् इत्यनेन सूत्रेण उञ् इति प्रत्ययः क्रियते। उञः वु इति अवशिष्यते, तस्य स्थाने अकादेशो भवति। उष्ट्र अक आदिवृद्धि औष्ट्र अक, अलोपे सति औष्ट्र अक औष्ट्रका, सुप्रत्ययः सस्य ऋत्विसर्गे सति औष्ट्रकः इति रूपं तत्र भवति सिद्धम्। समीचीनम्। ततः आम्, एतत् सूत्रगतः विचारः तु सम्पन्नः। अधुना प्रकृते अग्रिमं सूत्रम् अस्ति, तत् पठनीयम् अस्माभिः। सूत्रं भवति एवम्, उमोर्णयोर्वा, एवं खलु? तत्र उमोर्णयोः इति पञ्चमी विभक्तिः वर्तते, क्षन्तव्यः, षष्ठी विभक्तिः वर्तते, द्विवचनं। वा इति द्वितीयं पदम् अव्ययपदं वर्तते। एवं खलु? कथम् उमोर्णयोः इत्यस्य विग्रहः इति चेत्, उमा च ऊर्णा च इतरेतरयोगद्वन्द्वः प्रकृते भवति। अमा च ऊर्णा च अमोर्णे, तयोः उमोर्णयोः, एवं खलु? उमा च ऊर्णा च इति विग्रहः कृतः खलु, इतरेतरयोगद्वन्द्वः प्रकृते वर्तते। अतः उमोर्णयोः इति तत्र विगृह्यते। तत्र किं किम् अनुवर्तते इति चेत्, उष्ट्राद् उञ् इत्यस्मात् उञ् इत्यनुवर्तते, अवयवे च प्राण्यौषधिवृक्षेभ्यः इत्यस्मात् अवयवे इति अनुवर्तते, तस्य विकारः इति समग्रमपि सूत्रम् आयाति। ततः तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा, ये तत्सर्वमपि प्रकृते अनुवर्तते। ततः तत्र सूत्रार्थः द्रष्टव्यः अस्ति। व्याख्याता किं कथयति? उङीति शेषः, तावदेव। मूले तु उदाहरणानि एव दत्तानि सन्ति। सूत्रार्थः कः इति चेत्, षष्ठ्यन्तात् उमा इति शब्दात्, आकारान्तः यः शब्दः, अपि च ऊर्णा इति शब्दात् तस्य विकारः, तस्य अवयवः इत्यस्मिन् अर्थे तत्र उञ् इति
प्रत्ययः भवति विकल्पेन, यतः वा इति सूत्रे एव वर्तते, अतः विकल्पेन उञ् प्रत्ययः अत्र भवति। समीचीनम्। तर्हि तत्र उदाह्रियते औमकं, मूले पश्यामः, औमकम् औमम्, और्णकम् और्णम् इति इमानि रूपाणि द्रष्टव्यानि सन्ति। तत्र औमकम् इति खलु साध्यमानं वर्तते। तर्हि व्याख्याता कथयति उमा सस्यविशेषः इति। नाम सस्यविशेषः, यथा क्षेत्रेषु सस्यानि भवन्ति अथवा क्वचित् स्वयमेव उत्पन्नानि भवन्ति, क्वचित् तु उत्पाद्यन्ते, क्वचित् गृहेषु अपि अन्तः बहुदिनं यावत् यदि गृहस्य स्वच्छता अधिकं न कुर्मः तर्हि कदाचित् बीजसंयोगेन तत्रापि बहु कालात् परं सस्यानि एव न, तदेव विविधाः वृक्षाः अपि जायन्ते इति। अस्तु, सस्यशब्दस्य परिचयः अस्माकम् अस्ति एव। यद्यपि उमा इति शब्दः यः वर्तते तस्य अन्येपि बहवः अर्थाः वर्तन्ते। शिवस्य पत्न्याः अपि उमा इति नाम प्रसिद्धं वर्तते। तर्हि व्याख्यात्रा तद् स्पष्टीकरणं कृतं, नाम सस्यविशेषः। अग्रे च कथयन्नस्ति उमा स्यादतसी, क्षुमा इत्यमरः, क्षुमा वा उमा इति स्यात् वा इति सम्यक्तया लेखः किञ्चित् स्फुटः नास्ति। इति कोशस्य अर्थं, कोशस्य उद्धरणमपि यच्छन् अस्ति अत्र उमा इति शब्दस्य अर्थकरणाय इति। नाम एतेन उमा सस्यविशेषः इति अर्थः खलु कृतः, अतः। ततः उमायाः विकारः अवयवाः वा इत्यर्थः। नाम कस्य उदाहरणस्य अयं विग्रहः वर्तते। औमकम् इत्यस्य उदाहरणस्य अयं विग्रहो वर्तते। तर्हि तत्र किमुच्यते, तद् विग्रहः दृष्टः एव खलु। उमायाः विकारः अवयवः वा इति तत्र अर्थो गृह्यते। तर्हि अस्मिन् अर्थे तत्र तदेव औम प्राक्तनं रूपं वर्तते, औमकम् इति रूपं साधितं वर्तते। तर्हि कथं तत् उमाशब्दात् वुञ् प्रत्ययः खलु विहितः, वुञः स्थाने अकादेशः तत्र क्रियते। तदनन्तरं ङित्वात् आदिवृद्धिः भवति औम अक, औमक, तद् मकारोत्तरवर्तीयः अकारः वर्तते, तस्य लोपः क्रियते। औमक सस्य तत्र सु स्थाने अं पूर्वरूपादिकं विधाय औमकम् इति रूपं सिद्धं भवति। सम्यक्। तर्हि उमायाः विकारः अवयवः वा इति उच्यते। तत्रैव पक्षे उदाहरणान्तरमपि खलु वर्तते, इदमेव एकम् उदाहरणम् इति नास्ति किल। औमम् इत्यपि खलु उदाहरणमस्ति। तत्र कथयति अग्रे व्याख्याता किं, तृणधान्यानां च इति उमाशब्दः आद्युदात्तः इति। तृणधान्यानां च इति यद्वचनं वर्तते, एतेन वचनेन तदेव इति उमाशब्दः आद्युदात्तः, उमाशब्दस्य आद्युदात्तत्वं भवति। नाम स्वरविधानं वर्तते अत्र विशेषेण। ततः वुञभावे अनुदात्तादेश्च, एवं खलु। नाम आद्युदात्तत्वं यदा सम्पन्नं ततः वुञः अभावे, नाम वुञ् यस्मिन् पक्षे न भवति तस्मिन् पक्षे अनुदात्तादेश्च इति ऐ भावः औत्सर्गिकः अण इति। एवं खलु। तदा एतेन सूत्रेण औत्सर्गिकः अण अपि भवति इत्यर्थः। तत्र एवञ्च औत्सर्गिके अणि सति औमम् इत्यपि रूपं भवति इति उच्यमानं वर्तते। सम्यक्। अग्रे कथयति ऊर्णाशब्दस्तु फिट्स्वरेण अन्तोदात्तः इति। नाम ऊर्णा इति यः शब्दः वर्तते तस्य शब्दस्य विषये उच्यमानं वर्तते।
ततः ऊञभावे अनुदात्तादित्वात् अञ् इत्यर्थः। नाम ऊञः अभावे, नाम यस्मिन् पक्षे ऊञ् न भवति तस्मिन् पक्षे अनुदात्तादित्वात् अञ् एव भवति इति अर्थः। समीचीनम्। अग्रे कथयति ऊर्णा मेषादिलोम्नि स्यात् इति। कोशस्य उदाहरणमिदं वर्तते। नाम मेषादि आदिशब्देन तत्र तदेव छागादयः अपि ग्राह्याः अजादयः। मेषादिलोम्नि स्यात्। ऊर्णा नाम मेषाणां लोमानि यानि भवन्ति तेषां कृते उच्यते ऊर्णा इति। इत्यमरः नाम एवं रीत्या अमरकोशे वर्तते इति। तत्र अग्रे कथयति स्थूणोर्णे नपुंसके च इति लिङ्गानुशासनसूत्रं। नाम नपुंसके अपि भवति स्थूणोर्णे। स्थूण इति शब्दः ऊर्ण इति शब्दः नपुंसकलिङ्गे अपि भवति इति। स्त्रीलिङ्गे तु अस्ति एव। अमरकोशे ऊर्णा इति स्त्रीलिङ्गत्वेनापि उदाहृतं वर्तते इति। सम्यक्। तर्हि औमकम् इति रूपं तु पूर्वं साधितम् उमाशब्दात्। औमम् इत्यपि साधितं। तत्र च उमा इति सस्यविशेषः भवति इति पूर्वम् उक्तमेव। ऊर्णा इत्यस्यापि अर्थः अधुना उक्तः वर्तते। अतः कथं तत्र अर्थः नाम विग्रहः कथं नाम रूपं साधनीयमस्ति। और्णकम् और्णम् इति रूपद्वयं साधनीयं वर्तते। तर्हि तत्र ऊर्णायाः विकारः इति विग्रहः कर्तव्यः। इत्यस्मिन् विग्रहे तत्र तदेव उमोर्णयोर्वा इत्यनेन सूत्रेण ऊञ् प्रत्ययः। ऊञः पक्षे तदेव अकादेशादिकम् आदिवृद्ध्यादिकं सर्वं विधाय और्णकम् इति रूपं सिद्धं भवति। पक्षे तु और्णम् इति रूपं भवति। नाम यस्मिन् पक्षे ऊञ् इति न भवति। अनुदात्तादेश्च इत्यनेन अञः पक्षे तु और्ण इति रूपम् और्ण सु अम्पूर्वरूपादिकम् और्णम् इति रूपं भवति इति। इति अयं विशेषः उमोर्णयोर्वा इति सूत्रगतः भवति। तदेव मूले उक्तं खलु पश्यन्तु किम् ऊञभावे यथाक्रमम् अणयम् इति। नाम ऊञः अभावे अत्र यथाक्रमम् अण् इति प्रत्ययः ऐ इति प्रत्ययः च भवति इत्यर्थः। तत्र औमकम् इत्यत्र औमम् इत्यत्र औत्सर्गिकः अण्, और्णम् इत्यत्र तु तस्य तदेव अनुदात्तादेश्च इत्यनेन ऐ प्रत्ययः पक्षे भवति। अतः एवं रीत्या ऊञः अभावपक्षे अण अया च अत्र रूपद्वयम् अतिरिक्तं लभ्यते। अतः एव औमकम् औमम् और्णकम् और्णम् इति इमानि रूपाणि अत्र विकल्पसहितानि लभ्यन्ते। इदानीम् अग्रिमं सूत्रं वयं प्रविशामः। अग्रिमं च सूत्रम् अत्र भवति इदम् एण्याढञ् इति। तत्र एण्याः इति एकं पदं भवति। तद् षष्ठीविभक्तेः एकवचनान्तम् अस्ति। ढञ् इति प्रथमान्तं भवति। प्रथमाविभक्तेः एकवचनान्तं भवति। समीचीनम्। एणि इति शब्दस्य षष्ठी भवति एण्याः इति। तत्र शाकल्यलोपद्वारा विसर्गश्रवणं न जायते। प्रकृतसूत्रं प्रति अवयवे च प्राण्यौषधिवृक्षेभ्यः इत्यस्मात् अवयवे तस्य विकारः तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद् वा एतत् सर्वमपि अनुवर्तते। तत्र मूले तावत् साक्षात् उदाहरणमेव प्रदत्तं। किम् ऐणेयम् इति।
एण एणी अर्थात् तद् मृगी। अतः तत्र कथयति विग्रहं करोति व्याख्याता। पश्यन्तु, एण्याः अवयवः विकारः वा ऐणेयम् इति। तत्र एणी इति शब्दात् प्रकृतसूत्रेण ढञ् प्रत्ययः, ढस्य ए आदेशः व्याख्यात्रा उच्यमानं वर्तते। यस्य चेति इकारलोपः। आदिवृद्धिरपि कर्तव्या खलु, अतः ए स्थाने ऐ इति वृद्धिः भविष्यति। ऐणी एय, पुनः ईकारस्य लोपः। ऐण एय, ऐणेयासु सस्य ऋत्विसर्गे सति ऐणेयः इति रूपं सिद्धं भवति। ततः अग्रे कथयति, स्त्रीलिङ्गनिर्देशस्य प्रयोजनमाह एणस्य त्विति। मूले पश्यन्तु, एणस्य तु ऐणम् इति। एण्याः अवयवः विकारः वा यदि, तर्हि ऐणेयम् इत्येव रूपम्। एणस्य यदि नाम पुल्लिङ्गे विद्यमानस्य अथवा नपुंसकलिङ्गे विद्यमानस्य विकारः अवयवः वा यदि विवक्षितः, तर्हि तु तत्र ऐणम् इत्येव रूपं भवति। सम्यक्। तत्र तु औत्सर्गिकः अण एव भवति तस्य विकारः इत्यस्मिन् अर्थे, तस्य अवयवः इत्यस्मिन् अर्थे वा। अतः स्त्रीलिङ्गपुल्लिङ्गभेदात् प्रत्ययविधानभेदोऽपि वर्तते इति अत्र अवगन्तव्यम्। समीचीनम्। ततः अत्र अग्रे सूत्रम् उच्यते। किम्? अग्रिमं सूत्रं गोपयसोर्यत् इति। सूत्रे गोपयसोः इति एकं सूत्रम्, इत्येकं पदं षष्ठीविभक्तेः द्विवचनान्तं भवति। यत् इति प्रथमान्तं पदं द्वितीयं पदं भवति। गोपयसोः इत्यत्र विग्रहः एवं कथं, गौश्च पयश्च गोपयसि तयोः गोपयसोः इतरेतरयोगद्वन्द्वः भवति अत्र। समीचीनम्। अवयवे च प्राण्यौषधिवृक्षेभ्यः इत्यस्मात् अवयवे तस्य विकारः इति सूत्रं तद्धिताः प्रत्ययः परश्च समर्थानां प्रथमाद्वा इमानि च सूत्राणि अनुवर्तन्ते। सूत्रार्थः अत्र भवति, विकारार्थे तस्य विकारः तस्य अवयवः इत्यर्थद्वये षष्ठ्यन्तात् गो इति शब्दात् पयस् इति च शब्दात् षष्ठ्यन्तात् यत् इति प्रत्ययः भवति इत्यर्थः। एवं किल। तर्हि तत्र उदाह्रियते। पश्यन्तु, मूले गव्यं पयस्यम् इत्युदाहरणद्वयं प्रदत्तं। गव्यम् इति व्याख्याता कथयति, गोर्विकारोऽवयवो वा, नाम गोः विकारः अथवा अवयवः गव्यम् इति भवति। तर्हि गो य वान्तो यिप् प्रत्यये इत्यवादेशः। भवन्तः स्मरेयुरपि वान्तो यिप् प्रत्यये इति सूत्रपठनवेलायाम् अस्माभिः गव्यम् इदमेव उदाहरणम्, एतदेव च सूत्रं तत्र मूले स्मारितमासीत्, व्याख्यात्रा पठितमासीत् ग्रन्थकारेण इत्यपि वयं तत्र गत्वा द्रष्टुं शक्नुमः अथवा स्मरन्तः स्याम। एवमेव पयस्यं पयसो विकार इत्यर्थः। पयसशब्दात् यति सति पयस्य तावदेव सु अं पूर्वरूपादिकं विधाय पयस्यम् इति रूपं सिद्ध्यति। पयसः विकारः, पयसः अवयवो वा, अवयवार्थस्तु व्याख्यात्रा नोक्तः, पयसः अवयवः सम्भवति वा तत्तु द्रष्टव्यं। यतः तरलरूपं तद्, क्षीरस्यापि पयः इति नाम, जलस्यापि पयः इति नाम भवति इति वयं जानीमः। तत्र व्याख्यात्रा कश्चन विचारः उच्यमानः अस्ति, तत् पश्यामः। कथयति, सर्वत्र गोरजादिप्रसङ्गे यत् इत्येव सिद्धे
पूर्वं वार्तिकं खलु पठितं सर्वत्र गोः अजादिप्रसङ्गे यत् नाम यत्र यत्र गोशब्दात् अजादिः प्रत्ययः सम्प्राप्तः यथा अत्र औत्सर्गिकः अणेव यदि प्राप्तः तस्य विकाराद्यर्थेषु तर्हि अनेन नाम सर्वत्र गोरजादिप्रसङ्गे इति पूर्वम् उक्तमेव खलु तर्हि तद्बलात् प्रकृते यत् प्रत्ययः प्राप्त एव भवति खलु तर्हि तेनैव सिद्धे यद्विधानं नाम पुनरपि अत्र गोशब्दात् यद्विधानं गोपयसोर्यत् इत्यनेन यद् क्रियमाणम् अस्ति तत् मयड्वैतयोर्भाषायां भक्ष्याच्छादनयोः इति सूत्रं खलु पठितम् इति पाक्षिकमयटोबाधनार्थं नाम विकल्पेनापि प्रकृते मयट् न प्रवर्तेत तदर्थं प्रकृते यत् प्रत्ययः आरब्ध इति तस्य प्रयोजनमिदम् यद्यपि सत्यं सर्वत्र गोरजादिप्रसङ्गे यत् इत्यनेन यत् सिद्ध्यति तथापि एवं किल इति अयं कश्चन विशेषः अस्मिन् सूत्रे भवति। ततः प्रकृते अग्रिमं सूत्रम् अधुना पश्यामः। अग्रिमं सूत्रं वर्तते एवं द्रोश्च तावदेव प्रकृतसूत्रे द्वे पदे स्तः द्रोः इति एकं पदं च इति पदान्तरम् अर्थात् अन्यत् पदं भवति। द्रोः इत्यत्र द्रु इत्यस्य शब्दस्य पञ्चमी विभक्तिः भवति एकवचनं च भवति। तत्र प्रकृतसूत्रं प्रति यत् इत्यस्य अनुवर्तनं भवति। यदिति शेषः एषः कथयति व्याख्याता ततः पूर्वम् अन्यत् किं किम् अनुवर्तते तदेव प्रकृते गोपयसोर्यत् इत्यस्मात् सूत्रात् यत् इति अनुवर्तते। अवयवे च प्राण्यौषधिवृक्षेभ्यः इत्यस्मात् अवयवे तस्य विकारः तद्धिताः प्रत्ययः परश्च समर्थानां प्रथमा वा इति सर्वमपि अनुवर्तते। कोऽर्थः तत्र द्रु इत्यस्मात् शब्दात् अपि यत् इति प्रत्ययः भवति विकारार्थे अवयवार्थे च। मूले कथयति पश्यन्तु द्रुः इति शब्दस्य द्रुः इति पदस्य अर्थं कथयति किं कथयति द्रुर्वृक्षः द्रुः कस्य कृते उच्यते वृक्षः इत्यस्य कृते उच्यते नाम वृक्षस्य नामान्तरम् अथवा वृक्षस्य आख्यान्तरं भवति किं द्रुः इति। सम्यक् तस्य विकारः अवयवः वा द्रव्यं समीचीनं। तर्हि द्रुशब्दात् यत् प्रत्ययः भवति खलु यदि सति ओर् गुणः इत्यनेन उ स्थाने ओ भवति द्रो या तस्य अवादेशः केन वान्तो इ प्रत्यये द्रव्या सु पूर्वरूपं द्रव्यम् इति रूपं सिद्धं भवति। सम्यक् इति तत्र व्याख्यात्रा उच्यमानमस्ति किं पश्यन्तु एकाचो नित्यम् इति पूर्वं पठितं खलु इति मयटः ओरञ् इत्यस्य चापवादः नाम एकाचो नित्यम् इत्यनेन नित्यतया प्रकृते एकाच् खलु द्रुशब्दः अतः नित्यतया मयट् यथा न स्यात् अपि च उकारान्तः एषः शब्दः इति कृत्वा अञ् अपि अत्र न स्यात् यदेव स्यात् अतः अयम् आरम्भः कृतः वर्तते अपवादत्वेन एकाचो नित्यम् इत्यस्य ओरञ् इत्यस्य च इत्यर्थः। सम्यक् ततः परम् अस्मिन् सूत्रे एतावानेव विशेषः अग्रे सूत्रमुच्यते सूत्रमस्ति मानेवयः इति। तत्र
सूत्रे माने इति एकं पदं वर्तते, सप्तम्यन्तं, सप्तमीविभक्तेः एकवचनान्तं वर्तते। वयः, वयः इति प्रथमान्तं, वयसि इति शब्दस्य प्रथमाविभक्तेः एकवचनान्तं रूपं भवति। प्रकृतसूत्रात् प्रकृतसूत्रे द्रोश्च इत्यस्मात् सूत्रात् द्रोः इति पञ्चम्यन्तं पदमनुवर्तते। तस्य विकारः तद्धिताः प्रत्ययः परश्च समर्थानां प्रथमाद्वा इति इमानि च सूत्राणि अत्र अनुवर्तन्ते। समीचीनम्। तत्र सूत्रार्थः कः इति चेत् मानार्थे गम्यमाने, नाम नाम अर्थः सः एव, तस्य विकारः, विकारार्थः अपेक्षितः, परन्तु विकारार्थः अपि मानरूपः स्यात्। तद् उदाहरणे इतोपि अधिकं स्पष्टं भविष्यति। तादृशे मानरूपे विकारार्थे गम्यमाने द्रु इति शब्दात्, द्रु इति शब्दात् वय इति प्रत्ययः भवति। मया दोषः आचरितः पूर्वं। वयः इत्यत्र वयस् इति शब्दः मूलतः उक्तः, मया चिन्तितं वयः वयसि वयांसि इति स्यात्। तथा न, तथा न। प्रकृते एषः प्रत्ययः अस्ति, अकारान्तः प्रत्ययः एषः। कः? वय। व्याख्यातारं पश्यन्तु किं कथयति। आदौ कथयति द्रोरित्येव, मूले पश्यन्तु द्रोः इत्येव, नाम द्रु इति शब्दादेव। अग्रे कथयति माने विकारे गम्ये। मानन्नाम तद् परिमाणविशेषः, नाम मानाख्ये विकारे गम्ये। द्रुशब्दात् वय प्रत्ययः, एषः कः प्रत्ययः? वय इति प्रत्ययः। अस्य प्रत्ययस्य नाम वय, अकारान्तः एषः प्रत्ययः। वय प्रत्ययः स्यादित्यर्थः, नाम अयम् अर्थः अस्य वर्तते इति। तर्हि कथं विग्रहः? द्रोः विकारः मानं, नाम द्रोः परिमाणविशेषः मानशब्देन अत्र गृह्यते। नाम एतद् हस्तपरिमितं, हस्तपरिमितः वर्तते इदं काष्ठम्, अतः एतद् एतावदस्ति एतद् वक्तुं तत्र वयप्रत्ययः उच्यते। अतः द्रुवयं, तत्र उदाहरणं द्रुशब्दात् वयप्रत्ययः, तावदेव। द्रुवय सु अं पूर्वरूपादिकं विधाय द्रुवयम् इति रूपं सिद्धं भवति। अमरकोशस्य उदाहरणं ददाति। यौवतं ध्रुवयं पाय्यम् इति मानार्थकं त्रयम्। नाम मानं नाम परिमाणविशेषः एतैः शब्दैः गम्यते। यौतवं, यौवतम् इति न, यौतवं ध्रुवयं पाय्यं, मानार्थकं त्रयं, नाम मानार्थकाः इति शब्दाः भवन्ति। तत्र ध्रुवयम् इति एकं रूपम्, एकः प्रयोगः अत्र अस्माभिः साधितः इति एतत् सूत्रस्य विशेषो भवति। सम्यक्। ततः अग्रिमं सूत्रं तत्र पठ्यते। सूत्रं भवति एवं, साक्षात् अग्रिममेव वर्तते तत्रैव अष्टाध्याय्यां। फले लुक् इति, फले इति सप्तमी विभक्तेः एकवचनान्तं रूपं भवति। लुक् इति प्रथमाविभक्तेः एकवचनान्तं रूपं भवति। सम्यक्। तत्र अवयवे च प्राण्यौषधिवृक्षेभ्यः इत्यस्मात् अवयवे तस्य विकारः इति सूत्रं तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा इमानि च सूत्राणि अनुवर्तन्ते। मूले अर्थः उक्तः अस्ति, पश्यन्तु। विकारावयवप्रत्ययस्य लुक् स्यात् फले इति। नाम
फलं यदि अभिधेयं भवति अथवा फलार्थः गम्यमानः भवति तदा विकारार्थकस्य अवयवार्थकस्य च प्रत्ययस्य लुक् भवति। नाम यः कोऽपि प्रत्ययः तत्र विहितः भवति तस्य लुक् भवति इत्यर्थः। उदाह्रियते तत्र मूले पश्यन्तु, आमलक्याः फलम् आमलकम्, एवं खलु। तर्हि व्याख्याता कथयति आमलकम् इति, नाम आमलकम् इति रूपं साधनीयं वर्तते। तर्हि तदेव आमलकी भवन्तः जानीयुः औषधविशेषः, आयुर्वेदे प्रसिद्धः, अम्लस्वादयुक्तः। कथयति फलितस्य वृक्षस्य फलम् अवयवः विकारश्च। तस्मिन् मयटो लुकि लुक्तद्धितलुकि इति ङीषो लुकु इति कथयति। नाम तर्हि आरम्भः तत्र रूपसिद्धिः कथं वक्तव्या इति चेत् आमलक्याः फलम्, आमलकी इत्यस्मात् तत्र नित्यं वृद्धशरादिभ्यः इत्यनेन मयट् प्रत्ययः भवति। तस्याः विकारः खलु फलम्। ततः आमलकी मय इत्यवस्थायां फले लुक् इत्यनेन तस्य मयटः लुक् भवति, एवं खलु। तदेव कथयनस्ति एषः, नाम फलितस्य वृक्षस्य फलम् अवयवः विकारश्च तस्मिन् मयटो लुकि, नाम मयटः लुकि सति लुक्तद्धितलुकि इति ङेषः लुकु इति। नाम आमलकी इत्यत्र यः ङेष अस्ति तस्य ङेषः लुक् भवति, केन? लुक्तद्धितलुकि इत्यनेन। मूलशब्दः आमलकी इति आसीत् खलु, लुक्तद्धितलुकि इति च सूत्रम् अस्माभिः पूर्वं पठितमेव वर्तते। अतः तत्र तस्य नाम लुक्तद्धिलुक् इत्यनेन ङीषोऽपि लुक् भवति। अतः आमलक इति मूलशब्दः एव तत्र शिष्टः भवति। तेन तस्य नपुंसकलिङ्गे आमलकं नाम फलस्य विशेषणत्वं तद् गृह्णाति। तेन आमलकम् इत्येव रूपं तत्र भवति। एवं किल। लुक्तद्धितलुकि एषा व्यवस्था अस्माकं कृते च नूतना नास्ति, पूर्वं सूत्रं पठितं वर्तते। अतः फलम् इत्यस्य विशेषणं तत्र गृह्णाति। निष्पन्नम् आमलकम् इति विकाररूपम् अर्थं, विकाररूपं पदम्। अतः आमलकम् इत्येव वयं व्यवहरामः। सम्यक् इति कश्चन विशेषः फले लुक् इति सूत्रे भवति। अग्रिमं सूत्रम् अत्र वर्तते, प्लक्षादिभ्योऽण् इति। सूत्रे द्वे पदे स्तः, प्लक्षादिभ्यः इति एकं पदम्, अण् इति पदान्तरं। तत्र प्लक्षः आदिः येषां ते प्लक्षादयः तेभ्यः प्लक्षादिभ्यः एवं रीत्या अत्र बहुव्रीहिसमासः अवगन्तव्यः। अण् इत्यत्र तु प्रथमाविभक्तिः ज्ञायते एव। प्रकृते फले लुक् इत्यस्मात् सूत्रात् फले इत्यनुवर्तते। अवयवे च प्राण्यौषधिवृक्षेभ्यः इत्यस्मात् अवयवे इति अनुवर्तते। तस्य विकारः इति च अत्र सूत्रमायाति। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा ये तत्सर्वमपि अत्र अनुवर्तते। व्याख्याता कथयन् अस्ति पश्यन्तु। अस्तु, व्याख्याता किं कथयति तदपि पश्यामः, सूत्रार्थमपि पश्यामः। आदौ प्लक्षादिगणे ये शब्दाः पठिताः तान् शब्दान् एकवारं शृणुमः। ते के? प्लक्ष, न्यग्रोध, अश्वत्थ, इङ्गुरी, शिग्रु, रुरु, कक्षतु, बृहति, कर्कन्धु, कर्कन्धृ, एते शब्दाः। कर्कन्धृ प्रायः ऋकारान्तः शब्दः वा इति भाति, नैव, उकारान्तः एव। कर्कन्धू, पाठभेदः द्रष्टव्यः अन्तिमशब्दविषये। अस्तु,
सूत्रार्थः सरलतया अत्र चिन्त्येत यदि तर्हि प्लक्षादिगणे पठिताः ये सन्ति शब्दाः तेभ्यः तस्य विकारः अथवा तस्य अवयवः इत्यस्मिन् अर्थे औत्सर्गिकः प्रत्ययः नैव औत्सर्गिकः न अणैव अण भवति। नाम औत्सर्गिकः कैश्चित् अन्यैः बाधितो भवति, पुनः तस्यापि बाधनाय अण अत्र विधीयते। अण इति प्रत्ययो भवति, परन्तु सः विकारः फलात्मकः विकारः स्यात्, फलं विकाररूपेण लब्धं स्यात् इति सरलः अर्थः। अधुना व्याख्यातारं पश्यामः किं कथयति। विकारे अवयवे चेति शेषः इति, नाम अस्मिन् अर्थे अयम् अण भवति इत्यर्थः इति। ततः कथयति पश्यन्तु। तत्र शीघ्रु कर्कन्ध्र आमामाम् ऋकारान्तः एव शब्दः सः, नाम प्लक्षादिगणे अन्तिमः शब्दः यः मया पठितः सः ऋकारान्तः एव वर्तते। अतः तत्र उच्यते शीघ्रु कर्कन्ध्र शब्दयोः उवर्णान्तत्वाद् ऐ प्राप्ते। कथं? नैव पुनः भ्रमाय अस्ति एषा पङ्क्तिः। उवर्णान्तत्वात् इति वदति तर्हि कर्कन्ध्र इति शब्दः अपि ऋवर्णान्तः न स्यात्, उवर्णान्तः एव खलु स्यात्। अतः भवतां व्याख्यापाठः यदि कर्कन्धु इति अस्ति, उ श्रूयते यदि धकारात् परतः, तर्हि सम्यक्। यदि न, तर्हि तत् प्रायः सम्यक् कर्तव्यमिति मम भाति। अस्तु पुनः वदामि, शुद्धं कृत्वा वदामि। तत्र शीघ्रु कर्कन्धु शब्दयोः उवर्णान्तत्वात् ऐ प्राप्ते। केन? ओरैन् इत्यनेन। प्लक्ष न्यग्रोधादीनाम् अनुदात्तादित्वात् ऐ प्राप्ते। अणविधिः, नाम ऐ नापेक्षितः, अत्र अणैव अपेक्षितः। ऐ ङित्स्वरापत्तिः, सः नापेक्षितः, अतः अणैव विधीयते। तदेव औत्सर्गिकम् अणं प्रबाध्य एतैः उक्तैः सूत्रैः ऐं प्राप्तः भवति, परन्तु तमयमपि प्रबाध्य अणैव भवतु, एतदर्थम् अयम् अण, एतदर्थमिदम् अणविधानम् इत्यर्थः। एवं खलु? ततः इत्यतः विधानेति मूले किमपि इतोपि उक्तम् अस्ति, तद् द्रष्टव्यं। विधानसामर्थ्यां न लुकु इति, नाम फले लुक् इत्यनेन लुक् प्राप्यमाणः भवति खलु, गतसूत्रम् एव यद्वर्तते। अतः विधानसामर्थ्यात्, नाम अत्र विशेषेण अणः विधानसामर्थ्यात् तस्य लुक् न भवति इति उच्यते। तत्र एकम् उदाहरणं प्रदत्तं वर्तते मूले, किं? प्लाक्षम्। एवं खलु? प्लक्षस्य अवयवः विकारो वा फलम्। एवं अवयवार्थे अपि फलार्थ एव अपेक्षितः, नाम अवयवोऽपि फलभूत एव अपेक्षितः इति अर्थः। तर्हि प्लक्षस्य विकारः अवयवः विकारो वा फलम् इति विग्रहे प्लक्ष इत्यस्मात् अणप्रत्यये सति आदिवृद्ध्यादिकं विधाय अलोपे च सति प्लाक्ष इति रूपं तत्र सिद्धं भवति। ततः सुप्रत्ययः पूर्वरूपादिकं विधाय प्लाक्षम् इति रूपं तत्र लब्धं भवति। एवमेव अन्यानि अपि तत्र शब्दस्वरूपाणि गणे वर्तन्त एव। न्यग्रोध इत्यस्मात् नैयग्रोधम् इति, अत्र ऐजागमः भवति इति किमपि पूर्वं पठितं किल अस्माभिः। अश्वत्थ इत्यस्मात् आश्वत्थम्, इङ्गुदि इत्यस्मात् ऐङ्गुदं, शैग्रवं, रौरवं, रुरु इत्यस्मात् रौरव इति शब्दः, पुराणेषु नरकविशेषस्यापि नाम वर्तते रौरव इति। एवमेव अन्येषामपि सिद्धिः भवितुम् अर्हति इति अयं विशेषः अस्मिन् सूत्रे भवति। अद्यतनपाठे तावत् वयम् एतावन्तमेव भागम् अत्र पठामः। अग्रिमाणि सूत्राणि वयम् अग्रिमे पाठे पठिष्यामः। अत्रैव
सद्यस्तावत् वयम् उपसंहरणं कुर्मः। अत्रैव मङ्गलं भवति। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तद्धितेषु प्राग्द्वितीयप्रकरणस्यास्य अस्माकं क्रमे चतुर्थः एषः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।